शतशिभ्यो नमो महद्भ्यो नमो गुरुभ्यः सर्वोपरहितः प्रज्ञानघनः प्रत्यरद्धो ब्रह्मैवाहमस्मि। सम्प्रति वेदनारायणस्य सन्निधौ ब्रह्ममीमांसाशास्त्रमाश्रित्य कश्चन विचारः उपस्थाप्यते। तत्र धर्मार्थकाममोक्षाख्येषु चतुर्विधफलपुरुषार्थेषु मध्ये मोक्षैव परमः पुरुषार्थः इत्येषः वेदान्तसिद्धान्तः। तत्र च अर्थकामयोस्तावत् प्रत्यक्षेणैव प्रमाणेन अनित्यत्वम् अवगम्यते। महता परिकरबन्धेन सम्पादितोऽपि अर्थः कामश्च नाशमुपैति इत्यतः अर्थकामयोः प्रत्यक्षेणैव अनित्यत्वम् अवगम्यते। एवं धर्मोऽप्यनित्यः इति शास्त्रं वदति। तद्यथेह कर्मचितो लोकः क्षीयते एवमेवात्र पुण्यचितो लोकः क्षीयते इति श्रुतिः। ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति इति स्मृतिसहकृता श्रुतिः धर्मस्यापि अनित्यत्वं बोधयति। अवशिष्टस्य मोक्षः नित्यः न स पुनरावर्तते इति श्रुतिः मोक्षस्य नित्यत्वं ब्रवीति। अतः एतादृशस्य नित्यस्य मोक्षस्य प्राप्तये कः उपायः इति चिन्तायां बृहदारण्यकश्रुतिः ब्रवीति। आत्मा वा रे द्रष्टव्य श्रोतव्यो मन्तव्यो निदिध्यासितव्यः इति। श्रवणमनननिदिध्यासनादिभिः आत्मज्ञानं सम्पादयितव्यम्। तेन च मोक्षः अवाप्यते। स च एवञ्च अयं नित्यः मोक्षः श्रवणमनननिध्यासना अवाप्यते इति कृत्वा तादृश मोक्षस्य प्राप्तये श्रवणात्मकविचारपरं ब्रह्ममीमांसाशास्त्रं भगवान् बादरायणो मुनिः प्रणिनाय। तत्र च अथातो ब्रह्मजिज्ञासा इत्येतत् प्रथमं सूत्रम्। अनेन सूत्रेण तावत् ब्रह्मविचारः कर्तव्यो न वा इत्येवं संशये सति विषयप्रयोजनयोः सम्भवात् ब्रह्मविचारः कर्तव्यः इत्येवं सिद्धान्तिकम्। यदि ब्रह्म अस्ति तर्हि लक्षणप्रमाणाभ्यां खलु तस्य सिद्धिर्भवति। तस्य लक्षणं वक्तव्यं किल इत्याकाङ्क्षायां जन्माद्यस्य यतः इत्यनेन द्वितीयेन सूत्रेण तावत् भगवान् बादरायणः जगदुत्पत्तिस्थितिलयात्मकं ब्रह्मणः तटस्थलक्षणं प्रतिपादयामास। तत्रैव च ब्रह्मणि शास्त्रयोनित्वात् इत्यनेन तृतीयेन तावत् सूत्रेण शास्त्रप्रमाणकत्वम् इत्युक्तौ वेदप्रमाणकत्वं ब्रह्मणि प्रतिपादितम्। अनन्तरं च तत्तु समन्वयात् चतुर्थं सूत्रम्। अनेन तावत् सूत्रेण सर्वेषामपि उपनिषन्मन्त्राणां ब्रह्मण्येव समन्वयः। सर्वेऽपि उपनिषन्मन्त्राः प्रत्यक्षेण अथवा परोक्षेण वा ब्रह्मैव प्रतिपादयन्ति। तादृशब्रह्मज्ञानेन नित्यः मोक्षः अवाप्यते इत्येतत् प्रतिपादितम्। एवञ्च सति वेदान्तशास्त्रमेव परिसमाप्तम्। इतः परस्य ग्रन्थस्य किं प्रयोजनम् इति शङ्का भवति। तत्रापि शास्त्रकृद्भिरुक्तम् एवं प्रतिपादितेऽपि ब्रह्मणि न्यायपराः एवं स्मृतिपराः ये वर्तन्ते ते स्वकीयं मतं संस्थाप्य विरोधमुद्भावयन्ति। अतः तादृशविरोधपरिहाराय समन्वय अविरोधसाधनफलाख्य चतुर्ध्यायोपेतम् इदं शास्त्रं भगवान् बादरायणमुनिः प्रणिनाय। तत्र च किञ्चित् अधिकरणं वर्तते।
किञ्चिदधिकरणम् अत्र इदं विषयवाक्यं भवति अंगुष्ठमात्रः पुरुषः ज्योतिर्वा धूमकः अंगुष्ठमात्रः पुरुषस्तदा जनानां हृदये सन्निविष्टः त्वं स्वाच्छरीरे प्रबृहेन्मुञ्जादिवेशीकं धैर्येण इति कश्चन मन्त्रः। अनेन मन्त्रेण किं प्रतिपाद्यते इत्युक्तौ सर्वेषां प्राणिनां हृदये कश्चन अंगुष्ठमात्रः पुरुषः निवसति। अंगुष्ठमात्रः पुरुषः ज्योतिरिवा धूमकः अधूमकं ज्योतिः इत्युक्तौ अधूमकः अग्निः यथा प्रदीप्यते एवम् अधूमकज्योतिरिव विद्यमानं किञ्चित् तेजः हृदयकुण्डलीके सर्वेषां प्राणिनां वर्तते इति। ज्योतिर्वा धूमकः अंगुष्ठमात्रः पुरुषः ज्योतिर्वा धूमकः इत्येवम्। अयं पुरुषः किं जीवात्मा उत परमात्मा इति संशयः। यदि अयं पुरुषः परमात्मा तावत् न भवितुमर्हति कुतः इत्युक्तौ अंगुष्ठमात्रः पुरुषः इत्येवं तस्य पुरुषस्य अंगुष्ठमात्रपरिमितत्वं प्रमाणम् उक्तं वर्तते। एतादृशं प्रमाणं तावत् परमात्मनः न भवितुमर्हति कुतः स च तावत् परमात्मः नित्यः अव्ययः अनन्तः अजरः अमृतः इत्यादि शब्दैः तस्य अनन्तत्वं व्यापकत्वम् इत्यादि प्रतिपाद्यते। एवञ्च अत्र अंगुष्ठमात्रः पुरुषः इत्येवम् अंगुष्ठपरिमितं प्रमाणं प्रतिपादितमिति कृत्वा नायं पुरुषः तादृशः परमात्मा वेदान्तप्रतिपाद्यः परमात्मा भवितुमर्हति। प्रमाणस्य प्रतिपादितत्वादेव कश्चन जीवः हृदयकुण्डलीके प्रतिपादितः। एवञ्च इदं वाक्यं न परमात्मनि समन्वयति किन्तु जीवात्मनि वा क्वचित् समन्वयति। तथा च समन्वयः सर्वेषां मन्त्राणां ब्रह्मणि इत्येतत् न सिद्धं भवति इत्येवं प्राप्ते भगवान् बादरायणः इदं सूत्रम् आरचयति। शब्दादेव प्रमितः। प्रमितः इत्युक्तौ प्रमाणविशिष्टत्वेन प्रतिपादितः अयं पुरुषः परमात्मैव भवितुमर्हति न जीवात्मा कुतः शब्दादेव। अत्र अंगुष्ठमात्रः पुरुषो ज्योतिर्वा धूमकः तस्य परमात्मनः प्रतिपादकः कश्चन शब्दः अस्मिन् मन्त्रे वर्तते। तस्य सर्वव्यापकत्वरूपः गुणः एवं सर्वाधारत्वरूपः गुणः अस्मिन् मन्त्रे प्रतिपादितो वर्तते। सर्वात्मकत्वम् अथवा सर्वाधारत्वं सर्वस्येषाणः ईशानरूपः शब्दः अत्र प्रतिपादितो अत्र दृश्यते अस्मिन् मन्त्रे। तादृश सर्वेशितृत्वं तावत् जीवात्मनः कथञ्चिदपि न भवितुमर्हति। सर्वेशितृत्वं तावत् परमात्मनः एव भवितुमर्हति। अतः शब्दादेव प्रमितः प्रमाणविशिष्टत्वेन प्रतिपादितः अयं पुरुषः परमात्मैव भवितुमर्हति इत्येवम् अयं मन्त्रः परमात्मन्येव समन्वितः इत्येवम् अनेन अध्यायेन अस्य मन्त्रस्य परमात्मने समन्वयः प्रतिपादितः। तथा च सर्वेपि उपनिषन्मन्त्राः सच्चिदानन्दस्वरूपे ब्रह्मण्येव समन्वयन्ति इत्येष सिद्धान्तः इत्युक्त्वा विरमामि।